द्वात्रिंशं दशकं 32 यक्षकथा। पुरासुरा वर्षशतं रणीषु निरन्तरेषु त्वदनुग्रहेण विजित्य दैत्यान् जननीमपि त्वां विस्मृत्य दृप्ता नितरां बभूवुः। मयैव दैत्या बलवत्तरेण हता न चान्यैरितिशक्रमुख्याः देवा अभूवन्नतिदर्पवन्तः त्वं देवी चान्तः कुरुषे स्म हासम्। तच्चित्तदर्पासुरनाशनाय तेजोमयं यक्षवपुर्दधाना त्वं नातिदूरे स्वयमाविरासीः त्वां वासवाद्या ददृशुः सुरौघाः। सद्यस्किलाशङ्क्यततैरिदं किं मायासुरी वेति ततो मघोना अग्नेर्नियुक्तो भवतीमवाप्तः पृष्टस्त्वया कोऽसि कुतोऽसि चेति। स चाह सर्वैर्विदितोऽग्निरस्मि मय्येव तिष्ठत्यखिलं जगच्च शक्नोमि दग्धुं सकलं हविर्भुं मद्वीर्यतो दैत्यगणाजिताश्च। इतीरिता शुष्कतृणं त्वमेकं पुरो निधायाथ दहैतदाशु एवं ज्वलन्नग्निरिदं च दग्धुं कुर्वन् प्रयत्नं न शशाकमत्तः। स नष्टगर्भः सहसा निवृत्तः ततो नीलो वज्रभृता नियुक्तः त्वां प्राप्तवानग्निवदेव पृष्टो देवी स्वमाहात्म्यवचो बभाषे। मां मातरिश्वानमवेहि सर्वे व्यापारवन्तो हि मयैव जीवाः न प्राणिनः सन्ति मया विना च गृह्णामि सर्वं चलयामि विश्वम्। इत्युक्तमाकर्ण्य तृणं तदेव प्रदर्श्य चैतच्चलयेत्यभाणीः प्रभञ्जनस्तत्स च कर्म कर्तुम् अशक्त एवास्तमदो निवृत्तः। अथातिमानि शतमन्युरन्तः अग्निं च वायुं च हसन्नवाप त्वां यक्षरूपां सहसातिरोभूः सोऽधह्यतान्तस्वलघुत्वभीत्या। अथ श्रुताकाशवचोऽनुसारी ह्रीङ्कारमन्त्रं सचिराय जप्त्वा पश्यन्नु मां त्वां करुणाश्रुनेत्रां ननाम भक्त्या शिथिलाभिमानः। ज्ञानं परं त्वन्मुखतः स लब्ध्वा कृताञ्जलिर्नम्रशिरा निवृत्तः सर्वामरेभ्यः प्रददौ ततस्ते सर्वं तदिच्छावशगं व्यजानन्। ततः सुरादम्बविमुक्तिमापुः भवन्तु मर्त्याश्च विनम्रशीर्षाः अन्योन्यसाहाय्यकराश्च सर्वे मायुद्धवार्ता भुवनत्रयेस्तु। त्वदिच्छया सूर्यशशाङ्कवह्नि वायुवादयो देवी सुरास्वकानि कर्माणि कुर्वन्ति न ते स्वतन्त्राः तस्यै नमस्तेस्तु महानुभावे। ॐ श्रीमात्रे नमः।